अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीटी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। केन्द्रीय गृहमन्त्री अमित शाहः अद्य भवेत् गुजरात प्रवासे। प्रधानमन्त्रिणः नरेन्द्रमोदिनः जन्मस्थाने वडनगरे 300 कोटिरूप्यकाणां विकासकार्याणां कुर्यात् लोकार्पणम्। दिल्ल्यां विधानसभा निर्वाचनाश्रितः संघर्षः वर्धमानः। भाजपादलस्य अरविंद सिंह लवली, हरीश खुराना इत्येतौ अथ कांग्रेसदलस्य संदीप दीक्षितं समेत्य अनेके नेतारः कुर्युः अद्य नामाङ्कनम्। दिल्ल्यां तावत् पुनरपि वातावरणे परिवर्तनं लक्ष्यमाणं। राष्ट्रिय राजधानी क्षेत्रे जायमाना वृष्टिः तापमाने अपि न्यूनता इतोपि अंकितं गता। अन्ताराष्ट्रीय वार्तासु इस्राएल हमास इत्येतयोः मध्ये युद्धविराम विषयम् अवलम्ब्य सन्धिः। 15 मासेभ्यः जायमानः युद्धक्रमः स्यात् एतेन अवसितः। एतच्च आलक्ष्य प्रथमचरणे 33 बन्धकाः भवेयुः मोचिताः। अथ क्रीडा वार्तासु खो-खो क्रीडायाः विश्वचषक प्रतियोगितायां भारतीयं प्रभुत्वम् अक्षुण्णम्। भारतीये पुरुषवर्गस्य महिलावर्गस्य च दले प्रागुपान्त्यचक्रे सम्प्रविष्टे। सविजयं समूहे शीर्षस्तरे भारतीयं दलम्। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी महाराष्ट्र प्रवासावधौ 3 अग्रणी योद्धृजलपोतान् राष्ट्राय समर्पितवान्। मुम्बई स्थिते नौसेनायाः जलपोत निर्मातृ स्थले INS सूरत, INS नीलगिरि, INS वागशीर इत्येषां त्रयाणां प्रमुख नौसैन्य योद्धृजलपोतानां जलावतरणम् असौ ह्यः कारितवान्। INS सूरत इत्याख्यः जलपोतः विश्वस्मिन् विद्यमानेषु उत्कृष्टेषु विध्वंसक योद्धृजलपोतेषु अन्यतमः अस्ति। एतस्य निर्माणे प्रतिशतं 75 स्वदेशी सामग्रीणाम् उपयोगः जातः। एषः योद्धृजलपोतः अत्याधुनिकैः शस्त्रैः उन्नतसम्पर्कक्षमताभिः च समन्वितः अस्ति। INS नीलगिरि इत्येषः समुद्रे सुदीर्घकालं यावत् स्थातुं योग्यः अथ च उन्नतसुविधाभिः समन्वितः अपि अस्ति। तत्रैव INS वागशीर इत्येतस्य जलान्तर्वर्तिपोतस्य निर्माणं भारतस्य वर्धमानायाः सम्बद्ध विशेषज्ञतायाः प्रतिपादनं करोति। जलावतरण समारोहं सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी योद्धृजलपोतानां भारतनिर्मितिविषयं सगौरवम् उपस्थापितवान्। असौ उक्तवान् यत् भारतम् अद्यत्वे जगति अपि विश्वासपात्ररूपेण दायित्वशीलसहभागिरूपेण च अभिज्ञानं प्राप्नुवदस्ति इति। भारत विस्तारवाद नहीं, भारत विकासवाद की भावना से काम करता है। भारत ने हमेशा ओपन, सिक्योर, इंक्लूसिव और प्रॉस्परस इंडो पैसिफिक रीजन का समर्थन किया है। इसलिए जब समुद्र से सटे देशों के विकास की बात आई तो भारत ने मंत्र दिया सागर। सागर का मतलब है सिक्योरिटी एंड ग्रोथ फॉर ऑल इन द रीजन। सर्वेषां सहयोगः समेषां विकासः इत्येतां भारतनीतिम् उद्धरन् प्रधानमन्त्री तत्र उक्तवान् वयं सम्पूर्णक्षेत्रस्य सुरक्षां स्वदायित्वं मन्यामहे। वैश्विकसुरक्षायै वित्तीयव्यवस्थायै च भारतस्य विशिष्टा भूमिका अस्ति इति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः जन्मस्थाने वडनगरे आधुनिकता प्रसृता भवेत्। एतदर्थं गृहमन्त्री अमित शाहः अद्य वडनगरं प्राप्य प्रायः 300 कोटिरूप्यकात्मकानि विकासकार्याणि लोकाय अभ्यर्पयेत्। अमित शाहः वडनगरे पुरातत्त्वानुभवसङ्ग्रहालयस्य, प्रेरणासङ्कुलस्य अथ विशिष्टखेलपरिसरस्य च लोकार्पणं कुर्यात्। प्रेरणासङ्कुलम् एतत्
270 कोटिरूप्यकैः निर्मितम् अस्ति। प्रधानमन्त्री मोदी एतस्मिन्नेव विद्यालये प्रारम्भिकशिक्षां प्राप्तवान्। अमितशाहः वडनगरे एव प्रायः 3.33 कोटिरूप्यकैः निर्मितं विशिष्टखेलपरिसरमपि उद्घाटयेत्। वडनगरे अमितशाहः प्राचीनं हाटकेश्वरमन्दिरमपि गच्छेत्। कांग्रेसदलीयः नेता अथ नवदिल्ल्यासनतः कांग्रेसदलस्य प्रत्याशित्वं भजमानः सन्दीपदीक्षितः आपदलं पुनरपि भृशं तर्जितवान्। असौ पृष्टवान्, आपदलं सूचयेत् यत् मुख्यमन्त्रित्वेन आपदलीयः कः प्रत्याशी भवेत्, यतः आतिशी इत्येषा तु नाममात्रं मुख्यमन्त्रिपदासीना अस्ति इति। सन्दीपदीक्षितः उक्तवान् यत् अरविन्दकेजरीवालः प्रदूषणविषये अपि न किमपि उक्तवान्, अथ च केजरीवालः विकाससम्बद्धे कस्मिन्नपि विषये चर्चायै अपि सिद्धः न भवति इत्यपि तस्य आक्षेपः। दिल्ली की कोई माने या ना माने, सबसे बड़ी प्रशासनिक चुनौती आज हवा की पोल्यूशन है। देखिए बाहर क्या बुरा हाल है। एक शब्द नहीं बोला केजरीवाल ने, एक शब्द नहीं बोला विकास के एक भी मुद्दे पे। ना ये चर्चा करने को राजी हैं, ना चाहते हैं कि उसकी चर्चा हो। कांग्रेसदलेन नवदिल्ल्यां नूतनमुख्यालयस्य उद्घाटनं विहितं। सोनिया गान्धिः एतस्य उद्घाटनं कृतवती। एतस्मिन् उद्घाटनावसरे कांग्रेसदलाध्यक्षः मल्लिकार्जुन खड़गे अथ राहुल गान्धिः अपि उपस्थितौ आस्ताम्। इन्दिरागान्धिभवनम् इत्याख्यः कांग्रेसदलस्य नूतनः मुख्यालयः कोटलामार्गस्थितः अस्ति। यद्यपि उद्घाटनक्रमे तत्र कार्यालयनाम्नः विषये विवादः जातः। वादक्रमे श्रूयमाणमस्ति यत् मनमोहनसिंह नाम्ना एषः कार्यालयः करणीयः आसीत्। एतद्विषये भाजपादलस्य प्रविधिप्रकोष्ठप्रमुखः अमितमालवीयः कांग्रेसदलम् आक्षिप्तवान्। असौ उक्तवान् यत् कांग्रेसदलेन मनमोहनसिंहवर्यस्य सर्वदैव अपमाननं कृतमस्ति इति। भाजपा इत्येतस्य दलस्य नेत्रा शहजाद पूनावाला इत्येतेन अपि कांग्रेसदलीय नूतनमुख्यालयस्य नाम आलक्ष्य तद्दलं धिक्कृतम्। अथ उक्तं कांग्रेसदलेन परिवारवादस्य एव सदा सर्वदा समाश्रयणं विधीयते। असौ सधिक्कारम् एतदपि अवदत् यत् कांग्रेसदलं पूर्वप्रधानमन्त्रिणः अपि डॉक्टर मनमोहनसिंहस्य अपमानार्थं केवलं कार्यं करोति इति। राष्ट्रस्य एकतायै अखण्डतायै च हौतात्म्यं गतानां वीरभटानां सम्माननम् अभिलक्ष्य 77तमः भारतीयसेनादिवसः ह्यः अनुष्ठितं गतः। एषः दिवसः राष्ट्रस्य सुरक्षायै सर्वदा सर्वथा च तत्पराणाम् अस्माकं शस्त्रसम्पन्नानां सैनिकानाम् अचलप्रतिबद्धताम् अस्मान् स्मारयति। पुणेनगरे हि वस्तुतः सेनादिवसस्य एतस्य आयोजनं जातम् इति अवधेयास्पदम्। तत्र तावत् सेनाध्यक्षः जनरल उपेन्द्र द्विवेदी इत्यसौ अपि उपस्थितः आसीत्। असौ सैनिकानां पदसञ्चलनपरं सम्मानक्रममपि निरीक्षितवान्। सैन्यपदकादिभिः पुरस्कारैः अपि तान् असौ भूषितवान्। सेनाध्यक्षः जनरल उपेन्द्र द्विवेदी इत्यसौ उक्तवान् यत् अस्मदीया सेना प्रत्येकम् आह्वानं विरुध्य सर्वथा सज्जा अस्ति। एतत् समेत्य तेन सबलं समुद्घुष्टं यत् सैन्यशक्त्यां महिलानाम् अपि यथायथं पदोन्नतिः क्रियते इति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे दिल्ल्यामपि रेलमार्गीयं परिदृश्यं तीव्रगत्या परिवर्तमानमस्ति। रेलमन्त्री अश्विनी वैष्णवः अवदत् यत् संयुक्तप्रगतिशीलसङ्घटनस्य प्रशासनावधौ दिल्ल्याः रेलमार्गस्य विकासाय केवलानि 96 कोटिरूप्यकाणि एव दत्तानि आसन्, यानि अधुना प्रायः 68 कोटिरूप्यकाणि यावत् वर्धितानि सन्ति। धनराशिः एषः संयुक्तप्रगतिशीलसङ्घटनस्य प्रशासनावधौ जातस्य आवण्टनस्य अपेक्षया 27 गुणाधिकः इति ज्ञातव्यम्। मकरसंक्रान्तेः विशेषावसरे नवदिल्लीस्थ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य अन्ताराष्ट्रीय महर्षि विश्वविद्यालयस्य च संयुक्ततत्त्वावधाने नवदिल्ल्यां कुलपतेः प्रोफेसर मुरली मनोहर पाठकस्य अध्यक्षतायां विशिष्टव्याख्यानपरः ग्रन्थलोकार्पणपरः च कार्यक्रमः एकः सम्पन्नः। एतस्मिन् कार्यक्रमे मुख्यातिथित्वं मुख्यवक्तृत्वं च भजमानः संयुक्तराज्यामेरिकास्थस्य अन्ताराष्ट्रीय महर्षि विश्वविद्यालयस्य कुलाधिपतिः डॉक्टर टोनी नादर अथ अन्ये राष्ट्रियान्ताराष्ट्रियस्तरीयाः महनीयाः विद्वांसः वेदाः अथ वैश्विकी शान्तिः इत्येतं विषयमवलम्ब्य स्वस्वविचारान् समुपस्थापितवन्तः। अत्र डॉक्टर टोनी नादर इत्येतेन विलिखितस्य कॉन्शियसनेस इज ऑल देयर इज इत्येतस्य पुस्तकविशेषस्य अपि
लोकार्पणं जातं। तेन कार्यक्रमे वेदाधृताः स्वीयाः विचाराः प्रस्तुताः। Sarvam Kalvidam Ram. Everything is that same sagar of consciousness. Nirgun Nirakar Brahm or Sagun Sagar Brahm. They're all the reality that manifests in these different ways. And that is really the mission, I feel, of Vedabhumi Bharat, Devabhumi Bharat, to solve the problems of the world today, where people are in a restless way trying to grab from each other and to do whatever on the surface, like mad people running around. What we need is to ground ourselves in the self, and India, Bharat, can do that. India is the knowledge that can truly save the world today, and that's why we pay our pranams and our homage to all the great leaders who are promoting this knowledge, and to all of you who are maintaining it for all peace and harmony for the individual and society. अत्र उपस्थितैः विशेषतः नवदिल्लीस्थ श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य अन्ताराष्ट्रीय महर्षि विश्वविद्यालयस्य च महनीयैः विद्वद्भिः वेदाः अथ वैश्विकी शान्तिः इत्येतं विषयम् अवलम्ब्य स्वस्वविचाराः समुपस्थापिताः। Bhavatit Dhyan is a specific technique that has been used very widely to develop that full potential by connecting the individual with the inner Atma. And that develops the inner creativity, the inner potential of the student, and brings us to the deep roots of India as well, because it's the foundation is in consciousness and the ancient rishis. The founder of Maharshi International University was Maharishi Mahesh Yogi, and the knowledge that the Vedas are science. अत्र डॉक्टर टोनी नादर इत्येतेन विलिखितं कॉन्शियसनेस इज ऑल देयर इज इत्येतं पुस्तकविशेषम् आधृत्य किं वा वेदमाहात्म्यमपि समाश्रित्य वैदेशिकाः विद्वांसः विशेषतः स्वस्वविचारान् उपस्थापितवन्तः। The beauty of this book, that consciousness is all that there is really it's taking the ancient Vedic science knowledge that was seen by the rishis thousands of years ago. It's a good combination of modern science and Vedic science, Vedanta in the modern age. And it's also being used as a curriculum in many schools and universities. ये एक बहुत ही सिंपल बुक है किसी भी इंसान के लिए समझने के लिए इस मॉडर्न टाइम में, अभी के टाइम में, चाहे वो यंग स्टूडेंट्स हों या रिसर्च स्कॉलर्स हों। ये एक ऐसा बुक है, एक ऐसा टूल है जिससे हम अपनी वैदिक विजडम को एक मॉडर्न कॉन्टेक्स्ट में समझ पाएंगे। Vedic knowledge comes from the rishis, and the rishis bring it out from within themselves. That's rishi cognition of the Vedas. Rucho Akshare Parame Vyoman. The Vedas exist in the level of our own pure consciousness. Vedas are not just in the books. The Vedas are in consciousness. एतेन सहैव वार्ता संस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।